Namaste devotees. Bhaskar is one of the names of Lord Surya. The mantra that we are listening today is named as Bhaskarashtak Mantra. By listening to this powerful mantra, Sakala Kashta, that is, all types of difficulties will be destroyed, sins will be removed, and all unfulfilled wishes will be fulfilled. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Bhaskaraya Namaha. इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। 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 इष्टार्थदं सकलकष्टनिवारकं च। श्रीभास्करं मृगपतीश्वरमाश्रयामि। इष्टार्थदं सकलकष्टनिवारकं च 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 श्रीभास्करं मृगपतीश्वरमाश्रयामि।